साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडात् विमानम् विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पुरीम् अभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्धन् निखिलयतु बडै न्यग्रहीत् उग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्त तावत्त्वं रामशाली त्वरितमुपगत खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्धा स च किल गदया शार्ङ्गमभ्रंशयत्ते मायाता तं व्यहिंसीत् अपि तव पुरद तत्त्वयापि क्षणार्धम् नाज्ञायीत्याहुरेके तदिदम् अवयतं व्यास एव न्यषेधीत् क्षिप्त्वा सौभं गदाचूर्णितम् उदकनिधौ मंशुसाल्वेऽपि चक्रेण उत्कृत्ते दन्तवक्त्र प्रसभम् अपि पतन् अभ्यमुञ्चत् गदां ते कौमोदक्य हतोऽसावपि सुकृतनिधि चैद्यवत् प्रापदैक्यम् सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतार त्वय्यायाते तजाते किल कुरु सदसि द्यूतके संयताय क्रन्दत्या याज्ञसेन्या सकरुणमकृता चेलमालाम् अनन्ताम् अन्नान्दप्राप्त सर्वांशजमुनि चकिद्रौपदी चिन्तितोऽथ प्राप्त शाकानमश्नन् मुनिगणमकृता तृप्तिमन्तं वनान्ते युद्धोद्योगेत मन्त्रे मिलति सति वृतफल्गुणेन त्वमेक कौरव्ये दत्तसैन्यः करिपुरमगमो द्यूतकृत्पाण्डवार्तम् भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतोऽभू जिष्णोस्त्वं कृष्णसूत खलु समरमुखे बन्धुखादे दयालुं खिन्नं तं वीक्ष्य वीरं किमिदम् अयि सखे नित्य एकोऽयमात्मा को वध्य कोऽत्र हन्ता तदिह वधभियं प्रोज्यमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिम् अनयथाः दर्शयन् विश्वरूपम् भक्तोत्तं सेथ भीष्मे तव धरणि भरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत् अयुतसमधिकं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली इवाधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदात् अपाग युद्धे द्रोणस्य हस्ति स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्या दत्तचक्रस्थगितर्विमः प्रार्थयत् सिन्धुराजम् नागास्त्रे कर्णमुक्ते क्षितिम् अवनमयन् केवलं कृत्तमौलिं
तत्रैतत्रापि पार्थं किमिव न हि भवान् पाण्डवानाम् अकार्षीत्। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूत क्षयकृदत सुतं तत्पदे कल्पयित्वा यज्ञघ्नं वल्कलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणम् असमं वीक्ष्य यात पुरीं ते। संसुप्त द्रौपदेय क्षपणहत धियं द्रौणीमेत्यत्वदुक्त्या तन्मुक्तं भ्राममस्त्रं समहृत विजयो मौलिरत्नं च जन्ये उच्छित्यै पाण्डवानां पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन् अङ्गुष्टमात्रः किल जठरमगा चक्रपाणिर्विभो त्वम्। धर्मौघं धर्मसूनो अभिदधदखिलं छन्दमृत्युः स भीष्म त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्यात अश्वमेधैत्रिभिः अतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारका त्वं पवनपुरपते पाहि मां सर्वरोगात्। श्री गुरुवायूरप्पा शरणम्।